शुक्लां भरधरं विष्णुं विष्णुं शशिवर्णं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करभावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां श्रीहयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्जसम्भावितललाटकं हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं। வெற்றிவேல் முருகனுக்கு ஹரஹரோஹரா. லோகவீரியம் மகாபூஜ்யம் சர்வரக்ஷாகரம் விபும் பார்வதி ஹிருதயானந்தம் சாஸ்தாரம் பிரணமாம்யகம். சுவாமியே சரணமையப்பா. वागर्ताविव सम्पृक्तौ वागर्त प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीपार्वती परमेश्वराभ्यां नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परब्रह्मा तस्मै श्रीगुरवे नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। पीताम्बरं करविराजितचक्रशङ्खकौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशम् अनिशं हृदि भावयामि। कृष्णो रक्षतु मां चराचरगुरुः कृष्णं नमस्ये सदा। कृष्णेनैव सुरक्षितोऽहमसकृत् कृष्णाय दत्तं मनः। कृष्णादेव समुद्भवो मम विभो कृष्णस्य दासोऽस्म्यहम्। कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तुभ्यं नमः। श्रीगुरुवायूरप्पा शरणं। नम्राणां सन्निधत्ते सततमपि पुरस्तैरणभ्यर्थितानपि आर्तान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी ध्रुवमभिलषति व्यर्थमर्त्यव्रजोऽयं। श्रीगुरुवायूरप्पा शरणं। श्रीभट्टपादम् अनिशं हृदि भावयामि। वंशी विभूषितकरात् नवनीरदाभात् पीताम्बरात् अरुणबिम्बफलादरोष्टात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। കൈരണ്ടും കൂപ്പി ഞാൻ വീണ്ടും ഇറക്കുന്നു നീരജലോചന നിന്നോടായി. നീനു മഞ്ഞനെ കുമ്പിടേണ്ടാത്തോരു രീതിയിൽ നീ എന്നെ പാലിക്കുന്നായി. കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ. Good morning, everyone. Okay, so we still have 4 more stanzas to finish in 10. So we'll finish that and then we'll get into the review today. I think Jyoti ji, you are doing 10, right? So you can be a student today. Then Preeti, you can be a student. Okay, so we'll start from I think stanza 7 that we have to cover. तस्यातसर्गतिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः
Angadajayata bhriguscha vasishta dakshau Srinaradascha bhagavan bhavadangridasah. We saw in last class about kind of how all the various beings, everybody started coming into existence. First the four Sanaka rishis came, but then they said, you know what, we are not interested in creation. We are just, focusing on worshipping Narayana. So they said, we are not going to be able to contribute. Our responsibility is just to spread the word, right? So, or just meditate. So they kind of went there. Then next, from the between the eyebrows, Mrida came, who was crying for help, saying that I want to do something. How can I help? So he's called Rudra because of that. But then when the creation started happening across the 11 Rudras and the Rudranis, then they are actually representing the raw forces of nature. So that was not quite viable for creation. So that also, so Brahma said, okay, you know what, you go meditate, right? You're not quite ready for the process of creation to happen. So that happened in the fifth stanza. Then the sixth stanza, what's happening is, so the seventh stanza, what's happening is, from Brahma, if you look at the paragraph itself, it has all the names. So first, Marichi, Atri, Angirasa, Kratumuni, Pulaha, Pulastya, Brigu, and finally Narada. So all these are 10 beings or sages who are coming out of Brahma. Now, like we said, is none of these people have a concept of male versus female. That does not exist, right? For these sages, they can take any body they want, right? But they are actually coming out of Brahma itself right now. And in this context, also, they are not quite born, because if you remember, if you go back to the destruction of the worlds, like we spoke about, the top three worlds always remain after the Naimittika Pralaya, which is after every Kalpa of Brahma. So these beings or these sages are not quite gone and take a rebirth. All they do is they are also in a state of nothingness during that night of Brahma. And when the morning of Brahma, when the Pralaya gets over, they all come back again, because they all have certain responsibilities. So they all come back again and assist in the process of creation. Now, the Sapta Rishis are also part of this, because the Sapta Rishis changes with every Manvantara. So Manvantara, like we said, the whole one Kalpa of Brahma divided into 14 Manus. Each of the Manu has a duration called as a Manvantara. In each of the Manvantara, the Sapta Rishis change. Some of them remain the same. You can very simply think of it as the election that happens, kind of thing, right? Some people will remain, some people will change. So that's the exact kind of similar, very simple comparison. Anyway, so all of them come back again into existence. And finally, Sri Narada also comes, and the word Narada itself means, Nara means a human, right? And Da means the one who is actually able to deliver something of value. So Narada means the one who can deliver knowledge to humanity, right? And we'll see a lot about Narada in the next several set of Dasakams, how his involvement comes in various things. And while in movies, people may show him as a very funny person, he's the marketing genius for Narayana, because without Narada being in existence, the word Narayana wouldn't have spread anywhere, right? He's always there. He's just an extension of Narayana. There's no doubt about it. And he'll always come at the right point to guide people, to make sure they're going in the right direction. That's anyway the meaning of the word Narada. But anyway, all of these beings are coming into existence right now. So Tasyata Sarga Rasya Marichiratrihi. Marichir Atrihi. You can put a visarga at the end and comma. Next line, the is will go away. Tatrangiraha. Is there put a h to join Tatrangirah. Kratummunihi. Put a f to join Kratumunif. Pulahaha. Put a f to join Pulahaf. Pulastyaha. Angada Jayata Bhriguscha Vasishtha Dakshau, comma. Srinaradascha Bhagavan Bhavadangri Dasaha, was always devoted to your feet, your angri. Tasya tasargarasikasya marichiratrihi tatrangirah kratumunif pulahaf pulastyaham angadajayata bhriguscha vasishtha dakshau Srinaradascha Bhagavan Bhavadangri Dasaha. तस्याथ सर्गरसिगस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः
तस्याधसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदच्छौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः तस्यातसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठतक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः. The third line, Preeti, sorry, Brigushcha, just Brigushcha, Vasishtha. Brigushcha, okay. तस्यार्थसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः. ராஜேஷ், என்னோடதுல வந்து அந்த பிரபத்தியில ஸ்ரீநாரதஸ்ச பகவான் இருக்கு. ஆமா, அது வந்து you have to change it to Bhagavan because it is telling like in Sanskrit it's like hey Bhagavan, hey Lord, right? So that's what here that Narada is referred to as oh Lord, that's the meaning. So it's Bhagavan. Okay. I remove that there. It's wrong. Stanza 8. धर्मादिकान् अभिसृजन्नत कर्दमं च वाणीं विधाय विधिरङ्गज संकुलो भूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्. So next, after all of them, like in this case, even Daksha also comes in the previous one, right? So next, Dharmadeva comes. And then Kardama comes, and we'll see who this Kardama Prajapati is in the 14th and 15th Dasakam when the Kapila Avataram happens. So the Karmadeva, what do you call, Kardama also comes. So next, the next person who comes here is Vani or Vak, right? So now this is, so like we said, is one thing we have to be super clear is once that Vishnu is there who's beginning all the creation and Brahma is there, when Brahma comes, there's absolutely nobody else at that time. Everybody else is coming only from Brahma, right? So this Vak or Vani who's coming from Brahma, so it says Brahma gets attracted to her, right? Now we have to very carefully understand the meaning because it's not like attraction like we quite understand it, right? Because remember, at this time there are no genders because the gender is going to come only later. All of these are spiritual beings, so there's no gender or any of that separation here. So if you kind of break it down and you truly understand what this is referring to here is, so Brahma is the creator. So he is the conscious person who has intention of creation. That's Brahma. Now Vani or Vak in this case is talking about the knowledge or the tools which are actually, or the speech, knowledge or speech which is required to assist in creation. Right? So if you kind of think of it as if you want to do something, you need to have the intention to create and you need to have the knowledge and whatever speech or whatever abilities are required to create. And both of this has to coexist, right? One without the other is non-existence, right? So that is so when they're saying Brahma is getting attracted to it, or Brahma is going to join with this, with Vani, that's kind of what they're saying is saying the joining of an intent, which is the little bit of a force because you're intended of doing it, which is kind of more like a masculine energy of it. And then the wisdom, nurturing, understanding, which is more a feminine energy, right? Doesn't mean the person is a female. It is the feminine aspect of creation, right? So these two have to come together so that creation can actually proceed. Now, when that is coming together, what is happening is they say Brahma is going overboard into it. He's getting very attached to this knowledge and he's getting very attached to the process, the knowledge and the information here. So at that time, all the rishis are saying, Brahma, remember, for us to make progress, right, you have to always use your knowledge wisely. So you have to always separate out the intent and the knowledge. You do not get too attached to knowledge that you lose your intent or you lose your purpose. The knowledge is a tool to deliver your purpose. So they kind of remind Brahma on that. Anyway, not to go into too much of the details, but the net is all of these beings are coming. Vani also comes. Brahma gets attracted too much towards knowledge and the tools. And then they say, no, Brahma, you have to remain neutral. You have to focus on the process of creation. You leverage this knowledge and Vani and everything to help in the process of creation.
So that continues. So all the framework is being set up right now still, because no actual beings or no actual humans or nobody has come yet. So dharma dikan. So the easy way to say this would be to break that na. Dharma dikan abhisrijannata, if you want to. That will be easier to say that. Abhisrijannata kardamam cha, comma, vanim vidhaya bidirangaja sankulobhut. The word ing is coming. Anga, remember that word. Bidirangaja sankulobhut. Tvat bodhitais sanaka daksha mukhais tanujaihi. Put a visarga and comma at the end of that line. Tanujaihi. Next line, the ru becomes a u. Ut bodhitascha birarama tamo vimunchan. धर्मादिकान् अभिसृजन्नत कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन्. धर्मातिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनगदच्छमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन्. धर्मातिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनगदच्छमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन्. धर्मादिकान् अभिसृजन्नत कर्मधंश्च वाणिं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकतक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्. The first line la kardamam. Kardamam. Okay. And then the second vani, it's a long e. Vani vidhaya. धर्माधिकान् अभिसृजन्नत कर्दमं च वाणीन् विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकतक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन्. वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत्. So now that, so we think of a president coming, right? So, and then he has to establish the cabinet and all the respective people, which is what Brahma is really doing, because all these people are going to be helping Brahma with everything. So once that is established, then there are various rules, because like we saw how when Brahma initially created ignorance and all of that, he had to create tools so people will get over that ignorance and finally get back to the Supreme Lord. That was important. So that knowledge of the Vedas and everything, Brahma is giving that information to all of the people, all of the children, because they are the ones who have to now spread the word. They are the ones who are going to support everything. So he's talking about the Vedas and Puranas. Now, Puranas, some of them may not even have happened. But how does, because Brahma, there's no concept of time as in present, past, and future, right? For all these beings, they can see everything that is going to happen, everything that has happening, they have access to it. Because later on also we'll see when Narada will come and visit Krishna in Vrindavan, Narada will tell Krishna everything that is going to happen in the future. Of course, Krishna also knows, but Narada will say, I know you're going to be doing all this. I know you're going to get married to all these people. I know you're going to do this to Kamsa. They can see. So it's nothing like they can see. There's no concept of present, future, and past in this, right? So he's giving all this knowledge of everything that is going to happen to all of them, because they all know as well, right? That's what is happening here. So they all can continue to do their respective job. And then Brahma now is now contemplating, okay, how do I go about the process of creation? Because the population has to still happen in all the worlds, right? How do I go about it? Vedan Purana Nivahanapi Sarva Vidyaha, comma, Kurvan Nijanana Ganach, each sound,
Chaturananosav. Chaturananosav. Putreshu teshu vinidhaya sa sarga briddhim. So put a im. Put a im there at the end of the line, comma. Next line, the ma becomes a. Aprapnuvams tava padambujam ashrito bhut. Easy to break it that way. Padambujam ashrito bhut. Vedhan purana nivahanapi sarva vidhyaha kurvan nijanana gana chaturananoso putreshu teshu vinidhaya sasarga vriddhim aprapnuvams tava padambujam ashrito bhut. वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाश्चतुरार्ननोऽसौ पुत्रेषु तेषु विनिताय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाश्चतुरार्ननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राणुवंस्तव पदाम्बुजमाश्रितोऽभूत्. In the last line, aprapnuvams. अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्. And then the second line in Chaturananoso, no, I think I'm hearing sav from you. कुर्वन्निजाननगणाश्चतुरार्ननोऽसौ. Do you have sav, au, or so? Okay. Yeah, it's my it's and sav. Okay, I'll come back to you on that. I think I thought it was sav, but somehow this book I'm having says so. So let me just come back on that, okay? Okay. Stanza 10. Janhanupaya matade. பிரபத்தை வந்து சாரி சத்துரானோ சௌதா இருக்கு பிரபத்தில. That's how I also remember it, but I don't know if this book I have somehow has it as so. So I'm just checking here. Okay, so only. Okay, no, don't worry. Yeah, we are correct. That's it. Janhanupaya matadeha majo bibhajya stri pumsa bhavama bhajan manutadvadhubhyam ताभ्यां च मानुषकुलानि विवर्धयं स्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. So finally, all of these people are good for helping, but nobody is able to move the process of creation forward. So what Brahma does is, from his own energy, he splits his body into two halves. He creates two different people. One is the masculine aspect, one is the feminine aspect. So the masculine person is called as the Manu. So we spoke about Manvantara, right? So that Manu. So this Manu, he is considered more like a male, the kind of the definition of male like we call today, right? So that his purpose of Manu's purpose is to guide humanity, establishing whatever laws are required for proper living. And he's responsible for all the creation that's going to be happening in earth, as well as following and everything that is required for beings to function on earth. That is Manu's responsibility, right? So that is the male aspect of it, which is Manu, which is getting created. At the same time, Brahma also creates a female aspect, because in Hinduism, everything is a combination of male energy and female energy, right? Like we saw Brahma and Vani, also same thing. And similarly here, Manu and Shatarupa. So Shatarupa, so he's considered like the wife of Manu, but you can't literally take it husband and wife like we define nowadays, right? Because that wife is more like a human introduced term. But essentially what it is saying is Manu and Shatarupa coexist,
right? They always do things together. It's always they both have to be there for something to move forward. But you can loosely call it Shatarupa is the wife of Manu. So anyway, so Shatarupa and Manu are there, and Shatarupa represents the female, who is responsible for moving creation forward. So both of them, Manu and Shatarupa, everything we are going to see from now on going forward, right, are going to come from these beings we spoke about. We saw Daksha, we saw Kardama, we saw Manu, Shatarupa. Every single story that is going to be there in Srimad Bhagavatam and Narayanam, which is coming from one of these people. So because they are like the Prajapatis, or they are the progenitors, right, from whom all of this creation is going to happen. So Janan Nupaya Mata, I cannot quite break that word. Janan Nupaya Mata Deha Majo Vibhajya, Stri Pumsa Bhavama Bhajan Manu Tad Vadhubhyam ताभ्यां च मानुष कुलानि विवर्धयंस्त्वं, गोविंद मारुत पुरेश निरुंधि रोगान. So there's no concept of earth yet, just FYI, right? Because this Manu and Shatarupa, they're still in Swarga Loka, right? They're all there, but so we'll only come to what is happening to earth and creation of that further later. So जानन्नुपायमतदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. जानन्नुपायमधदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. जानन्नुपायमधदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. जानन्नुपायमतदेहमजो विभज्य स्त्रीपुंसभावमपजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. जानन्नुपायमतदेहमजो विभज्य स्त्रीपुंसभावमपजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान्. Krishnaya Parabrahmane Namah. Of course, the last line, "O Govinda, please eradicate all my ailments." Right, that ends this. Okay, awesome. So we'll go through the review. So the way I normally do the review is I won't stop you or correct you or anything. So if anybody makes mistake, that's okay. It's part of the learning process, right? Only if you need me to help you with the tune, or if you have a problem with a word, you stop and call me out, and then I will tell you or I'll help you. Okay, otherwise we'll just literally go in the sequence. How much ever we are able to finish today, we'll finish. Whatever we are not, we'll continue in the next class. So I think let me just look at the list. I think we had the last one was posted by Padmaja, and then Shailaja Naishadam updated I think a portion of it. So anyway, so you all have that list. So I think Nalini, you are starting first, right? So I'll go on mute. Can you hear me well? Yeah, I can hear you. Yeah. Okay. Om Shri Krishnaya Parabrahmane Namaha. Dasakam 1. Bhagavan Mahimanu Varnanam. Sandranandavabhotatmakamanupamitam Kaladeshavadhibhyam Nirmuktam Nityamuktam Nigamashatasahasrina Nirbhasyamanam Aspastam Drustamatri Punaruru Purushadhatmakam Brahmatattvam Tattavadbhati Sakshat Guru Pavanapuri Hanta Bhagyam Jananam Yevam Dullabhya Vastunyapi Sulabhataya Hastalabdhi Yadanyat Tanva Vacha Dhiya Va Bhajati Patajanaha
क्षुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेव आश्रयामः सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छद्वात् यतच्छाधितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः तत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्वरूपं सत्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावली केलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्दसन्दोहमन्तः सिंचत् संचिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टादे सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसाद्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरैरमेरन् नम्राणां सन्निधत्ते सततमपि पुनस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमद्धिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मधस्त्वं विशेषात् ऐश्वर्यादीशतेन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपथमधुरे चेतनास्फीतभाग्याः त्वं चात्मा रामयेवेति अतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि श्रीकृष्णाय परब्रह्मणे नमः। ओम श्री कृष्णाय परब्रह्मणे नमः। ओम श्री गुरुभ्यो।
सूर्यस्पर्धिकिरीडमूर्ध्वतिलगभोद्भासि भालान्तरम् कारुण्याकुलनेत्रमाद्रहसिदोल्लासं सुनसापुडम् गन्धोद्यन्मरक्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटलश्रीवत्सदीपं भजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्केरि पङ्गेरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तावाक्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महिदं सम्मोहनं मोहनात् कान्तं कान्तिनिधानोऽपि मधुरं माधुर्यधुर्याधपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतो आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेषु भी तेनास्याभद कष्टमच्युत विभो त्वद्रूपमनोज्ञगत् प्रेमस्थैर्यमयाद् अचाबलबलाच्चाबल्यवाक्तोदभूत् लक्ष्मीस्तावकरामणीय हृदैवेयं परोश्रुस्तेरति अस्मिन्नद्यपदि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वद्ध्वानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तस्वेषा वसति स्थिरैव यदिद प्रस्तावदत्तादराम् एवं भूतमनोज्ञदा नवसुधा निष्यन्त्य सन्दोहनम् त्वद्रूपं परिश्चित्रसायनमयं चेदोहरं शृणुताम् सद्यः प्रेरदये मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिच्यत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्या विहितो योगः स योगद्वयत् कर्मज्ञानमयाद्भुषोत्तमतरो योगीश्वरं गीयते सौन्दर्यकरसात्मकै त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिनिःश्रममेव विश्वपुरुषैः रभ्यारमावल्लभाम् निष्कामं नियतः स्वधर्मचरणं यत्कर्मयोगाभिधम् तत्तुर्येद्य फलं यदौपनिषदज्ञानोपलभ्य पुनः त्वत्त्वव्यक्ततया सुधर्गपदरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलन्याचर्य निर्यन्मरलः बोधे भक्तिपथे दिवुचिततां यायन्ति किं तावता क्लिष्टात्तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः छिद्रात्वमृते विचिन्त्य बहुः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामुदश्चरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रमोदपदवीं क्लेशदस्तन्वती सद्यः सिद्धीकरिष्यत्ययी विभो सैवास्तु मे त्वत्पदप्रेमपौटीरसाद्रदाश्रुतधरं वातालयाधीश्वर ॐ श्रीकृष्णाय नमः। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति बत विष्णो कुरु दयाम्
भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढाः जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरिचित्सदानन्दाद्वैतप्रसरपरिमग्नः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो भवन्मिथ्या रथ्या वपुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् यधूय क्लेशान्मे कुरु चरणयुग्मं धृतरसं भवेत् क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनम् अथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदीं त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चो द्रोमाञ्चो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु परञ्चोऽपि सुखिनो भवत् स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तं संझटित कुरु मां कंसदमना किमुक्तैर्भूयोभिः तव हि करुणा यावदुदयात् अहं तावद्देव प्रहित विविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् अथ शक्तिव्यक्तं नतिनुति निषेवा विरचयन् ॐ श्रीकृष्णाय परब्रह्मणे नमः। अष्टांग योग वर्णनम योग सिद्धि वर्णनम च दाशकम 4 कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिवीर्यमैर्हि आप्लवादिनियमैश्च पाविता कूर्महे धृतममी सुखासनं पङ्कजाद्यमपि वा भवत्परा तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मला इन्द्रियाणि विषयादतापहृत् यास्महे भवदुपासनो मुखाः
अस्फुते वपुषिते प्रयत्नतो धारयेम दिशना मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुता वभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावसात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमन्तरम् ब्रह्मरूपमयि ते बभाषते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्यतो आरभे महि च धारणाधिकम् इत्थमभ्यसननिर्भरोलसत्त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम सुखनारदादिवते त्वत्समाधिविजये तु यः पुनः मंक्षुमोक्षरसिकक्रमेण वा योगवास्यमनिलं सदाश्रयैः उन्नयात्यज सुष्मनयसनैः लिङ्ग Andingate ungaloda tune just went off one line. So this one linga deham api start fresh because I think just one Okay. Nalla you are doing. Can you help me start off with that, Rajesh? Linga deham api santyajan. Okay. Linga deham api santyajannато लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवरलक्षपक्षगैः उत्तरायणजूस च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्रदहनो स्मरान्दये यते ईयते भवदुपाश्रयस्तदा वेदसाह पदमतः पुरैव वा तत्र वा तव पदे तव वसन् प्रकृतप्रलय एति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महोनिल द्योमहत् प्रकृति सप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनवृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयात् उच्चरन्तमणिलेश पाहि माम् श्रीकृष्णाय ब्रह्मणे नमः श्रीकृष्णाय परब्रह्मणे नमः विराट पुरुषोत्तु पति प्रकारवर्णनम् व्यक्ताव्यक्तमिदं न किञ्चित् भवत् प्राकृत प्रक्षये. Rajesh, can you help me with the tune for this one? This is the 4-liner tune. Vyakta vyaktamidam na kinchita bhavata prakruta prakshaye. मायायां गुणसंयरुद्ध त्वय्या घटायां लयं नो मृत्युश्च तदामृतं च सम्भूत् नाह्नो न रात्रे स्थितिः तत्रैकस्तमपि शिष्यताः किल परानन्द प्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहाः विश्वं च कार्यं विभो चिल्लीला प्रतिमेयुषी त्वयि तदा
निर्लीनातमाययुः तेषां नैव वदन्त्य सत्त्वमयि भोः सख्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च पराधिकालविगतविक्षं शिक्षात्मिकं बिभ्रेणे त्वयि चुक्षुभे त्रिभुवनि भावाया माया स्वयं मायातः खलु कालशक्तिरखिल दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकस्य विदुः तस्या सहाया क्रियां माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात् भवता सञ्चोदिता सच्वयं माया च खलु बुद्धितात् त्वम् असृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहम् इत्युबोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहान् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोऽपि बहुलं विष्णो भवत्प्रेरणात् सोऽहं त्रिगुणात् क्रमात् त्रिविधताम् आसाद्य वैकारिको भूयास्तैजस्तामसावित भवन् आद्येन सत्त्वामन देवानिन्द्रिय मनोनिकृता दिश वातार्क पाश्यस्विनो वह्नीन्द्राच्युत मित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानस बुद्ध्ययन्कृतमिलात् चित्ताख्य व्यर्था वितन् तच्चन्तः कर्णविभो तव बलात् सत्त्वांस एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तात्मसंसात् पुनः तन्मात्रं नभशो मरुत्पुरपते शब्दो जनि त्वद्बलात् शब्दव्योम ततः ससर्जित विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महत चोरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् आध्यादधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्रकाशयस्तात्मसात् एते भूतगणा सतेन्द्रियगणाः देवश्च जातः प्रतं नोषे भुवनान्त निर्मितविधौ देवैरभिस्तदा त्वं नानविध शुक्तिभिर्नुतगुणाः तत्त्वान्यमूल्या विशन् चेष्टाशक्तिमुदीर्य तनिघटयान् हैरण्यमण्डं व्यदाह अण्डं तत्खलु पूर्वषष्ठसलिले तिष्ठत्सहस्रं समाह निर्बिन्दन् नत्र चतुर्दश सजात् रूपं विराडाप्यवयम् सहस्रैः ऊर्ध्वनिवाहैः निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्य सर्वमयात् इति श्री नारायणी पंचदशकं समाप्तम्। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 6 विराट देहस्य जगतात्मत्वं वर्णनम्। एवं 14 जगन्मयतां गतस्य
पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्घनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवघनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोष्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणाश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादय स्वरगुणामुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहावसनं तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्निखास्ते श्रोणीस्थलं मृगगणाः पदयोर्निखास्ते हस्त्युष्ट्रसैन्धव मुखाः गमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहुचारुरुयुग्मचरणं करुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोम जीयादिदम्बपुरनिर्वचनीयमीश ईदृक् जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनीते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् श्रीकृष्णाय परब्रह्मणे नमः। Shailaja and Aisharam, I think you are doing 7, right? And I thought in the second round, right, sir, Rajesh sir? No. I was going to do 3 and 7, but in the second round. Okay, it's okay. Preeti, can you do 7 today then? I think you can. Sure. No, I can do 7, but I thought someone else's turn. I did not want to take it. I think it was your turn because it was in the first list. If you're ready today, you can do it today. I'm ready. Yeah. Okay, I can do it. Thank you.
Shri Krishna Parabrahmane Namaha. Let me be on the video, sorry. Yeah. Shriman Narayaneeyam Dasakam. Evan Deva Chaturdashatmaka Jagadrupena Jatah Punas Tastorthwang Kalu Satyaloka Nilaye Jatosi Dhata Swayam Yam Sham Samti Hiranya Garbhamakilat Trailokya Jivatmakam Yo Bhut Sphitara Jo Vikara Vikasannanasi Sruksharasaha Soyam Vishwa Visarga Datta Hridaya Sampashyamana Swayam Bodham Kalvana Vapya Vishwa Vishayam Chinta Kulastasthivana Tavatvan Jagatam Pate Tapatapetyavaham Hi Vaihayasim Vani Menamashishrava Shruti Sukham Kurvan Stapah Preranam Can you hear me? Kosau Mamabadat Pumaniti Jala Purne Jagan Mandale Dikshu Dvikshya Kimapyanikshitavata Vakyarthamutpashyata Divyam Varsha Sahasra Matta Tapasa Tena Tvamaradhitas Radhitaha Tasmai Darshita Vanasi Swanilayam Vaikuntha Mekadbhutam Maya Yatra Kadapi no Vikurute Bhate Jagadbhyo Bahihi Shoka Krodha Vimoha Sadhva Samukha Bhavastu Durangataha Sandra Nanda Jhari cha Yatra Parama Jyotif Prakashatmake Tatte Dhama Vibhavitam Vijayate Vaikuntha Rupam Vibho Yasminnama Chaturbhuja Harimani Shyama Vadatatvisho Nana Bhushana Ratna Deepita Disho Rajadvimanalaya Bhakti Prapta Tatha Vidhonnata Pada Divyanti Divya Janaha Tatte Dhama Nirasta Sarva Shamalam Vaikuntha Rupanjayet Nana Divya Vadhuja Nairabhivruta Vidyullata Tulyaya Vishwonmadana Hrudya Gatralataya Vidyotita Shantara Tvatpadambuja Saurabhaika Kutukal Lakshmi Swayam Lakshyate Yasmin Vismayaniya Divya Bhivibhavam Tatte Padandehi Me Tatraivam Pratidarshite Nijapade Ratnasana Dhyasitam Bhasvat Kotila Satkirita Kataka Dhyakalpadi Prakriti Srivat Sankita Matta Kaustubha Mani Chayarunam Karanam Vishvesham Tava Rupa Maikshat Vidhistatte Vibho Bhatume Kalam Bodha Kalaya Komala Ruchi Chakrena Chakrandisham Avrunvana Mudara Manda Hasita Syanda Prasannananam Rajat Kambu Gadari Pankajadhara Srimad Bhuja Mandalam Srashtustikaram Vapustava Vibho Madroga Mudvasayet Društva Sambhuta Sambramah Kamala Bhustvat Pada Pathoruhe Harsha Vesha Vasam Vado Nipatita Pritya Krutarthi Bhavan Jana Syeva Manishitam Mama Vibho Jnatam Tada Padaya Dvaita Bhavat Swarupa Paramitya Chashtatam Tvam Bhaje Atamre Charane Vinamra Matatam Hastena Haste Sprishan Bodhaste Bhavitana Sarga Vidhibhir Bandhopi Sanjayate Itya Bhashya Giram Pratyoshya Nitaram Tachitta Gudha Swayam Sruštautam Samudairayassa Bhagavan Ullasayollaghatam Iti Sri Krishna Parabrahmane Namaha. Shri Krishnaya Parabrahmane Namaha. Dashakam 8. Pralaya Varnanam Jagat Shrishti Prakara Varnanam Cha.
एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्रामकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्थितदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च भवद्विलासान् दिनावसाने तसरोजयोनिः शुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जतरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवदाम्नां चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमः प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम् ततस्वदीया दयिनाभिरन्ध्राद् उतञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्बोरुहकुट्मलं ते कलेबरातोयपते प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वदामभिर्ध्वान्तमलं न्यकृन्तत् संफुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णु श्रीकृष्णाय परब्रह्मणे नमः। My video is coming, right? Okay. Om Shri Krishna Parabrahmane Namaha. Namaste Rajeshji. Jagat Srishti Prakhara Varnana. स्थितः स कमलोद्भवः तव हीनाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ताननः चतुर्वदना तामगात् विकसदष्टदृष्ट्यम्बुजाम् महर्नवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतश्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वनां स्वयोगबलविद्यया समवरूढवान् प्रौढधीः
त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिकां विवरमार्गगोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रदीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैः दृढसमाधिबन्धोल्लसत्प्रबोधविशतीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत् कटकहेय कटकहारकेयूरयुङ्मणिस्फुरितमेखलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् गलतलोल्लसत्कौस्तुभम् वपुस्तदयी भावये कमलजन्मने धर्षितम् श्रुतिप्रकरधर्षित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णित स्वगुणभं हि मा पाहि माम् लभस्व भुवनत्रयी रचनदक्षतामक्षताम् गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्व किल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरिमाददाः मुदितचेतसं वेदसम् शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वरा त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः श्रीकृष्ण परब्रह्मणे नमः। दशकं 10 सृष्टि वेदवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयाणि तथा तिरश्चां च दिङ्मनुष्यनिवहानभिदेवभेदान् मिथ्याग्रहास्मि मदिराकविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधाः ससृष्ट्वा उद्दामतामसपदार्थविधान दोनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूय सनातनमुनिं च सनल्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृह्पूर्णवाणीं तावत् प्रकोपमुदितं प्रधिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हा विरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनाम एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृति
रुद्रशङ्खः सम्पूर्यमाण भुवनत्रयभीतचेदाः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितै सनगदच्छमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानभि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्तिरोगान् श्रीकृष्णाय परब्रह्मणे नमः। ॐ श्रीकृष्णाय परब्रह्मणे नमः। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचाधिया वा भजति बत जनः शुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतैन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वात् यदच्छादित पुरसुखचित् गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूषरूपे निर्लीनानेकमुक्तावली सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मानौ निष्कलस्त्वं सकल इति वचः स्त्वकालास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तम अतिरोधायकं सत्वरूपं सत्वं धृत्वा ददासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्कलीला निलयमनम् अमृतस्यन्दसन्दोहमन्तः सिञ्चेत् सञ्चित्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भव खेदावहा जीवभाजां
इत्येवं पूर्वमालोचितम् अजितमया नैव मध्याभिजाने नोचेज्जीवाः कथं वा मधुरतरमिदं त्वत्वपुश्चित्रसाद्रम् नैत्रैश्चोत्रैश्च पीत्वा परमरसा सुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं शुद्रं तं शक्रवाटी द्रुमम अभिलषति व्यर्थम् अर्थिव्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यात् ईशितेन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वयुच्चैरारमन्ति प्रतिपदमधुरे चेतनाः स्वीतभाग्याः त्वं चात्मा राम एवेत्यतुलगुणाधार शौरे रमन्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलम् अपि यशो निःस्पृहैषोपगीतम् अङ्गासङ्गा सदा क्षीरखिल विदसि न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भवत् शब्दमुख्याश्रयोऽसि ॐ श्रीकृष्णाय परब्रह्मणे नमः. Dasakam 2 Bhagavad Rupa Varnanam. सूर्यस्पर्धि किरीटम् ऊर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापूटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तम महारत्नाङ्गुलीयाङ्गित श्रीमद्बाहुचतुष्क सङ्गद गदा शङ्खारि पङ्केरूपाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरम् त्वद्रूपम् आश्चर्यतोऽप्याश्चर्यम् भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात् चाबलबलात् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपथे ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्तादरा एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् यासिञ्चत्यपि शीतबाष्पविसरैः
आनन्दमूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्म ज्ञानमयात् भृशोत्तमतरो योगीश्वरैः गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिः निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्य फलं यदोपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः बोधे भक्तिपथे तवापि उचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रदातृततरं वातालयाधीश्वर कृष्णाय परब्रह्मणे नमः. We'll stop here today. We'll end with this Dasakam. We won't have time to do the rest. So very good job, all of you. We'll continue with 3, from the next class, and we'll do it up to 10 or whoever is left, right? We'll finish that. Then we'll start with 11, okay? सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानां कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि. Thank you, everyone. Bye. Thank you, Rajesh. Thank you, Rajesh. Thank you, Rajesh.